कामाक्षि देव्यम् बतवार्द्रदृष्ट्या मूकस्वयम् मूककविर्यथासीत् तथा कुरु त्वम् परमेश जाये त्वत्पादमूले प्रणतम् दयार्द्रे उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरी उत्तिष्ठ जगदाधारे त्रैलोक्यम् मङ्गलम् कुरु शृणोषि कश्चिद्ध्वनिरुत्थितम् तम् मृदङ्गभेरीपटगानकानाम् वेदध्वनिम् शिक्षितभूसुराणाम् शृणोषि भद्रे कुरु सुप्रभातम् शृणोषि भद्रे ननु शङ्खघोषम् वैतालिकानाम् मधुरम् च गानम् शृणोषि मातः पिककुक्कुटानाम् ध्वनिम् प्रभाते कुरु सुप्रभातम् मातर्निरीक्ष्य वदनम् भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयम् प्रविष्टः दृष्टुम् त्वदीयवदनम् भगवान् दिनेशो ख्यायाति देवि सदनम् कुरु सुप्रभातम् पश्याम्ब केचिद्धृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काश्चित् शुभाङ्ग्योऽनुवाद्यहस्ताः तिष्ठन्ति तेषाम् कुरु सुप्रभातम् भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुम् महेशदयिते स्तुतिपाठकास्त्वाम् तिष्ठन्ति देवि समयम् तव काङ्क्षमाणाः उत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातम् मातर्निरीक्ष्य वदनम् भगवान् त्वदीयम् नैवोत्थितः शशिधिया शयितस्तवाङ्गे सम्बोधया सुगिरिजे विमलम् प्रभातम् जातम् महेशदयिते कुरु सुप्रभातम् अन्तश्चरन्त्यास्तव भूषणानाम् झल् झल् ध्वनिम् नूपुरकङ्कणानाम् श्रुत्वा प्रभाते तव दर्शनार्थी द्वारिस्थितोऽहम् कुरु सुप्रभातम् वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्बा त्वम् वरडम्बरम् गिरिसुता गङ्गा च गङ्गाजलम् कालीतालयुगम् मृदङ्गयुगलम् वृन्दा च नन्दा तथा नीला निर्मलदर्पणम् धृतवती तासाम् प्रभातम् शुभम् उत्थाय देवि शयनात् भगवान् पुरारिः स्नातुम् प्रयाति गिरिजे सुरलोकनद्याम् नैको हि गन्तुमनघे रमते दयार्द्रे उत्तिष्ठ देवि शयनात् कुरु सुप्रभातम् पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् भगवस्तवाग्रे तेषाम् जनानाम् कुरु सुप्रभातम् लावण्यशेवधिम् अवेक्ष्य शिरम् त्वदीयम् कन्दर्पदर्पदलनोऽपि वशम् गतस्ते कामारिचुम्बितकपोलयुगम् त्वदीयम् द्रष्टुम् स्थिताः वयमये कुरु सुप्रभातम् गाङ्गेयतोऽयमवगाह्य मुनीश्वरास्त्वाम् गङ्गाजलै स्नपयितुम् बहवो घटाम् च धृत्वा शिरस्सु भवतीम् अभिकाङ्क्षमाणाः द्वारि स्थिता हि वरदे कुरु सुप्रभातम्
मन्दारकुन्दकुसुमैरभिजाति